कण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भो नवभिरपि मूलप्रकृतिभिः चतुश्चत्वारिंशत् पशुदलकलाशत्रिवलया त्रिरेखाभिः सार्धं तव शरणकोणा परिणता त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं कवीन्द्राकल्पन्ते कथमपि विरिञ्चित् प्रभृतयः यदा लोकौत्सुक्यात् अमरललनायान्ति मनसा तपो विद्दुष्प्रापामपि गिरीशसायुज्य पदवी नरं वर्षीयांसं नयनविरसं नर्मसुजडम् तवापाङ्गालोके पतितमनुधावन्ति शतशः गळद्वेणी बन्धाः कुचकलशविस्त्रस्तसिचया हठात्युट्यत्काञ्च्यो विगळितदुकूला युवतयः क्षितो षट् पञ्चाशद् विषमधिकपञ्चाशदुदके हुताशे द्वाषष्टिश्चतुरधिकपञ्चाशदनिले दिवि द्विषत्रिंशत् मनसि च चतुष्षष्टिरिति मयोघास्तेषामप्युपरि तव पादाम्बुजयुगम् जोत्स्ना शुद्धां शशियुतजटा जूटमकुटा वरत्रा सत्राण पटिकघटिका पुस्तककरा सकृनत्वा नत्वा कथमिव सतां सन्निदधते मधुक्षीरद्राक्षा मधुरि मधुरीणा फणितय कवीन्द्राणां चेत कमलवनबालातपरुचिं भजन्ते ये सन्त कतिचिदरुणामेव भवति विरिञ्चि प्रेयस्य सरलतरशृङ्गारलहरी गभीराभिर्वाग्भिर्विदधति सवारञ्जनममी कवित्रीभिर्वाचां शशिमणिशिलाभङ्गरुचिभिः वशिन्याद्याभिस्त्वां सहजननि सञ्चिन्तयति यः सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवि मदनकमलामोदमधुरै छायाभिस्ते तरुणतरणि श्रीसरणिभिः दिवं सर्वामुर्वीम् अरुणिमनिमग्नां स्मरति यः भवन्त्यस्यत्र सद्वनहरिणशालीन नयना सहोर्वश्यावश्याः कति कति न गीर्वाणगणिका बिन्दुं कृत्वा कुचयुगमधस्तस्य तदधो हकारार्धं ध्यायेत् हरमहिशिले मन्मथकला ससद्य संक्षोभं नयति वनिता इत्यति लघो त्रिलोकीमप्यासु प्र
पतिरविन्दुस्तनयुः इरन्ते मङ्गेभ्य हिरणनिकुरुम्ब अमृतरसम् रुदित्वा माधत्ते किमकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टां दृष्ट्या सुखयति सुधाधारशिरया